सर्वव्याधिहर वा रोगनाशन वैष्णवकवचं। हरिरुवाच सर्वव्याधिहरं वक्ष्ये वैष्णवं कवचं शुभं येन रक्षा कृता शम्भोर्नात्र कार्या विचारणा प्रणम्य देवमेशानामजं नित्यमनामयं देवं सर्वेश्वरं विष्णुं सर्वव्यापिनमव्ययं बध्नाम्यहं प्रतीकारं नमस्कृत्य जनार्दनम् अमोघा प्रतिमं सर्वं सर्वदुःखनिवारणं विष्णुर्ममग्रतः पातु कृष्णो रक्षतु पृष्ठतः हरिर्मे रक्षतु शिरो हृदयं च जनार्दन मनो मम ऋषिकेशो जिह्वं रक्षतु केशवः प्रातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः प्रद्युम्नः पातु मे घ्राणामनिरुद्धस्तु चर्म च वनमाले गलस्यन्तं श्रीवत्सो रक्षतामदः पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं दक्षिणं तु गदादेवी सर्वासुरनिवारिणे उदरं मुसलं पातु पृष्ठं मे पातु लङ्गलम् ऊर्ध्वं रक्षतु मे शृङ्गं जङ्घे रक्षतु नन्दकः पार्ष्णे रक्षतु शङ्खश्च पद्मं मे चरणावुभौ सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा वराहो रक्षतु जले विषमेषु च वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु सांख्याचार्यस्तु कपिलो दातु सम्यं करोतु मे श्वेतद्वीपनिवासे च श्वेतद्वीपं नयत्वजः सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात् हंसो मत्स्यस्तथा कूर्मः पातु मां सर्वतो दिशं त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु तथा नारायणो देवो बुद्धिं पालयतां मम शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनं वडवामुखो नाशयतां कल्मषं यत्कृतं मया पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः दत्तात्रेयः प्रकुरुतां सपुत्र पशुबान्धवं सर्वानरेन्नाशयतु रामः परशुना मम रक्षोघ्नस्तु दशरथिः पातु नित्यं महाभुजः शूलं हलेन मे हन्याद्रमो यादवनन्दनः प्रलम्बकेशि चाणूर पूतना कंसनाशनः कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु अन्धकारतमो घोरं पुरुषं कृष्णपिङ्गलं पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकं ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्ययं स्मरणाद्देवदेवस्य विष्णोरमिततेजसः सिद्धिर्भवतु मे नित्यं तथा मन्त्रमुदाहृतं यो मां पश्यति चक्षुर्भ्यां यञ्च पश्यामि चक्षुषा सर्वेषां पापदुष्टानां विष्णुर्बध्नातु चक्षुषे वासुदेवस्य यच्चक्रं। तस्य चक्रस्य ये त्वरा ते छिन्दन्तु पापानि मम हिंसन्तु हिंसकान्। राक्षसेषु पिशाचेषु कान्तारेष्वटवीषु च विवादे राजमार्गेषु द्यूतेषु कलहेषु च नदे सन्तारणे घोरे सम्प्राप्ते प्राणसंशये अग्ने चौरनिपातेषु सर्वग्रहनिवारणे विद्युत्सर्पविषोद्वेगे रोगे वैविघ्नसङ्कटे जप्यमेतज्जपेन्नित्यं शरीरे भयमागते। अयं भगवतो मन्त्रो मन्त्राणां परमो महान् विख्यातं कवचं गुह्यं सर्वपापप्रणाशनं स्वमायाकृतिनिर्माणं कल्पान्तगहनं महत्। ॐ अनाद्यन्त जगद्बीज पद्मनाभ नमोऽस्तु ते, पद्मनाभ नमोऽस्तु ते, पद्मनाभ नमोऽस्तु ते। ॐ कालाय स्वाहा, ॐ कालपुरुषाय स्वाहा, ॐ कृष्णाय स्वाहा, ॐ कृष्णरूपाय स्वाहा, ॐ चण्डाय स्वाहा, ॐ चण्डरूपाय स्वाहा, ॐ प्रचण्डाय स्वाहा, ॐ प्रचण्डरूपाय स्वाहा, ॐ सर्वाय स्वाहा, ॐ सर्वरूपाय स्वाहा। ॐ नमो भुवनेशाय त्रिलोकदात्रे इह विटि शिविति शिविति स्वाहा। ॐ नमः अयोखेतये ये संज्ञापय दैत्य दानव यक्ष राक्षस भूत पिशाच कूष्माण्डान्तापस्मार कच्छर्दन दुर्धराणामेकाहिक द्वयाहिक त्र्याहिक चातुर्थिक मौहूर्तिक दिनज्वर रात्रिज्वर सन्ध्याज्वर सर्वज्वरादीनां लूता कीटकण्टकपूतना भुजङ्ग स्थावर जङ्गम विषादीनामिदं शरीरं मम पथ्यं त्वं कुरु स्फुट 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 प्रकोट लफट विकटदंष्टः पूर्वतो रक्षतु। ॐ है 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 दिनकर सहस्रकाल समाहतो जय पश्चिमतो रक्ष। ॐ निवि निवि प्रदीप्त ज्वलन ज्वालाकार महाकपिल उत्तरतो रक्ष। ॐ विलि विलि मिलि मिलि गरुडी गरुडी गौरी गान्धारी विषमोह विषम विषमां महोहयतु स्वाहा। दक्षिणतो रक्ष मां पश्य सर्वभूतभयोपद्रवेभ्यो रक्ष रक्ष जय जय विजय तेन हीयते रिपुत्रासाहङ्कृतवाद्यतो भय हृदय वो भयो भयं दिशतो च्युतः तदुदरमखिलं विशन्तो युगपरिवर्त सहस्रसङ्ख्येयोस्तमलमिव प्रविशन्ति रश्मयः। वासुदेव सङ्कर्षण प्रद्युम्नश्चानिरुद्धकः सर्वज्वरान्ममघ्नन्तु विष्णुर्नारायणो हरे विष्णुर्नारायणो हरे विष्णुर्नारायणो हरे। श्री नारायणार्पणमस्तु श्री नारायणार्पणमस्तु श्री नारायणार्पणमस्तु।